श्रीभूवराहस्तोत्रम्। ऋषय ऊचु। जितं जितं ते जितयज्ञभावना त्रयीं तनुं स्वां परिधुन्वते नमः। यत्रो मगर्तेषु निलिल्युरध्वराः तस्मै नमः कारणसूकराय ते। रूपं तवैतन्ननु दुष्कृतात्मना दुर्दर्शनं देव यदध्वरात्मकम्। छन्दांसि यस्य त्वचे बर्हिरोमस्वाज्यं दृशे त्वङ्घ्रिषु चातुर्होत्रम्। सृक्तुण्डासीत्स्रुव ईशनाशयो क्रीडोदरे च मसाः कर्णरन्ध्रे। प्रासित्रमास्ये ग्रसने ग्रहास्तु ते यच्छर्वणं ते भगवन्नग्निहोत्रम्। दीक्षानुजन्मोपसदः शिरोधरम् त्वं प्रायणीयोदयनीयदंष्ट्रः। जिह्वा प्रवज्ञस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवो हि ते। सोमस्तु रेतः सवनान्यवस्थितिः संस्थाविभेदास्तव देवधातवः। सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः। नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने। वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्या गुरवे नमो नमः। दंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधर भूसभूधरा। यथा वनान्निःसरतो दता धृता मतं गजेन्द्रस्य सपत्रपद्मिनी। त्रयेमयं रूपमिदं च सौकरम् भूमण्डलेनाथ तदा धृतेन ते। चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः। संस्थापयैनां जगतां सतस्थुषा लोकाय पत्नीमसि मातरं पिता। विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निनिवारणावधाः। कः श्रद्धधीतान्यतमस्तव प्रभो रसां गताया भुवहुर्विबर्हणम्। न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदं ससृजेति विस्मयम्। विधुन्वता वेदमयं निजं वपु जनस्तपः सत्यनिवासिनो वयम्। सटाशिखोद्धूतशिवाम्बुबिन्दुभिः विमृज्यमाना भृशमीशपाविताः। स वै बत भ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः। यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहिशम्। इति श्रीमद्भागवते महापुराणे तृतीयस्कन्धे श्रीवराहस्तोत्रम्। श्रीवराहप्रादुर्भावो नाम त्रयोदशोऽध्यायः। श्रीवराहकवचम्। आद्यं रङ्गमिति प्रोक्तं विमानं रङ्गसंहितं श्रीमुष्णं वेङ्कटाद्रिं च सालग्रामं च नैमिषं तोयाद्रिं पुष्करं चैव नरनारायणाश्रमम्। अष्टौ मे मूर्तयः सन्ति स्वयं व्यक्ता महीतले। श्रीसूत उवाच। श्रीरुद्रमुखनिर्णीतमुरारिगुणसत्कथा सन्तुष्टा पार्वती प्राह शङ्करं लोकशङ्करम्। श्रीपार्वत्युवाच। श्रीमुष्णेशस्य माहात्म्यं वराहस्य महात्मनः श्रुत्वा तृप्तिर्न मे जाता मनः कौतूहलायते। श्रोतुं तद्देव माहात्म्यं तस्माद्वर्णय मे पुनः। श्रीशङ्कर उवाच। शृणु देवि प्रवक्ष्यामि श्रीमुष्णेशस्य वैभवं यस्य श्रवणमात्रेण महापापैः प्रमुच्यते। सर्वेषामेव तीर्थानां तीर्थराजोऽभिधीयते। नित्यपुष्करिणी नाम्नी श्रीमुष्णेया च वर्तते। जाता श्रमापहा पुण्या वराहश्रमवारिणा विष्णोरङ्गुष्ठसंस्पर्शात् पुण्यदा खलु जाह्नवी। विष्णुः सर्वाङ्गसम्भूता नित्यपुष्करिणी शुभा महानदी सहस्रेण नित्यदा सङ्गता शुभा। सकृत् स्नात्वा विमुक्ताशु सद्यो याति हरिपदम्। तस्या आग्नेयभागे तु अश्वत्थच्छाययोदके स्नानं कृत्वा पिप्पलस्य कृत्वा चापि प्रदक्षिणं दृष्ट्वा श्वेतवराहं च मासमेकं नयेद्यदि कालमृत्युं विनिश्चित्य श्रिया परमयायुतः। आधिव्याधिविनिर्मुक्तो ग्रहपीडा विवर्जितः भुक्त्वा भोगाननेकांश्च मोक्षमन्ते व्रजेद्ध्रुवम्। अश्वत्थमूलेऽर्कवारे नित्यपुष्करिणी तटे वराहकवचं जप्त्वा शतवारं जितेन्द्रियः क्षयापस्मारकुष्ठाद्यै महारोगैः प्रमुच्यते। वराहकवचं यस्तु प्रत्यहं पठते यदि शत्रुपीडा विनिर्मुक्तो भूपतित्वमवाप्नुयात्। लिखित्वा धारयेद्यस्तु बाहुमूले गलेऽथवा भूतप्रेतपिशाचाद्या यक्षगन्धर्वराक्षसाः शत्रवो घोरकर्माणो ये चान्ये विषजन्तवः नष्टदर्पा विनश्यन्ति विद्रवन्ति दिशो दश। श्रीपार्वत्युवाच। तद्ब्रूहि कवचं मह्यं येन गुप्तो जगत्त्रये सञ्चरेत्येव वन्मत्यः सर्वशत्रुविभीषणः। येनाप्नोति च साम्राज्यं तन्मे ब्रूहि सदाशिव। श्रीशङ्कर उवाच। शृणु कल्याणि वक्ष्यामि वाराहकवचं शुभं येन गुप्तो लभेन्मत्यो विजयं सर्वसम्पदम्। अङ्गरक्षाकरं पुण्यं महापातकनाशनं सर्वरोगप्रशमनं सर्वदुर्ग्रहनाशनं विषाभिचारकृत्यादिशत्रुपीडानिवारणं नोक्तं कस्यापि पूर्वं हि गोप्यात् गोप्यतरं यतः वराहेण पुरा प्रोक्तं मह्यं च परमेष्ठिने। युद्धेषु जयदं देवि शत्रुपीडानिवारणं वराहकवचात् गुप्तो नाशुभं लभते नरः। वराहकवचस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः छन्दोऽनुष्टुप् तथा देवो वराहो भूपरिग्रहः। प्रक्षाल्य पादौ पाणी च सम्यगाचम्य वारिणा कृतस्वाङ्गकरन्यासः सपवित्र उदन्मुखः। ॐ भूर्भुवः सुवरिति नमो भूपतियेऽपि च नमो भगवते पश्चात् वराहाय नमस्तथा। एवं षडङ्गं न्यासं च न्यसेदङ्गुलिशुक्रमात्। नमः श्वेतवराहाय महाकोलाय भूपते यज्ञाङ्गाय शुभाङ्गाय सर्वज्ञाय परात्मने स्रवतुण्डाय धीराय परब्रह्मस्वरूपिणे। वक्रदंष्ट्राय नित्याय नमो तैर्नामभिक्रमात्। अङ्गुलेषु न्यसेद्विद्वान् करपृष्ठतलेष्वपि। ध्यात्वा श्वेतवराहं च पश्चान्मन्त्रमुदीरयेत्। ध्यानम्। ॐ श्वेतं वराहवपुषं क्षितिमुद्धरन्तं शङ्घारि सर्ववरदाभययुक्तबाहुं ध्यायेन्निजैश्च तनुभिः सकलैरुपेतं पूर्णं विभुं सकलवाञ्छितसिद्धयेजम्। कवचम्। वराहः पूर्वतः पातु दक्षिणे दण्डकान्तकः। हिरण्याक्षहरः पातु पश्चिमे गदयायुतः। उत्तरे भूमिहृत् पातु अधस्ताद्वायुवाहनः। ऊर्ध्वं पातु हृषीकेशो दिग्विदिक्षु गदाधरः। प्रातः पातु प्रजानाथः कल्पकृत्सङ्गमेव तु। मध्याह्ने वज्रकेशस्तु सायाह्ने सर्वपूजितः। प्रदोषे पातु पद्माक्षो रात्रौ राजीवलोचनः। निशेन्द्रगर्वः पातु पातुषः परमेश्वरः। अटव्यामग्रजः पातु गमने गरुडासनः। स्थले पातु महातेजः जले पात्वनीपतिः। गृहे पातु गृहाध्यक्षः पद्मनाभः पुरोवतु। झिल्लिकावरदः पातु स्वग्रामे करुणाकरः। रणाग्रे दैत्यः पातु विषमे पातु चक्रभृत्। रोगेषु वैद्यराजस्तु कोलो व्याधिषु रक्षतु। तापत्रयात् तपोमूर्तिः कर्मपाशाच्च विश्वकृत्। क्लेशकालेषु सर्वेषु पातु पद्मापतिर्विभुः। हिरण्यगर्भसंस्तुत्य पादौ पातु निरन्तरम्। गुल्फौ गुणाकरः पातु जङ्घे पातु जनार्दनः। जानो च जयकृत् पातु पातुरुपुरुषोत्तमः। रक्ताक्षो जघने पातु कटिं विश्वम्भरोऽवतु। पार्श्वे पातु सुराध्यक्षः पातु कुक्षिं परात्परः। नाभिं ब्रह्मपिता पातु हृदयं हृदयेश्वरः। महादंष्ट्रस्तनौ पातु कण्ठं पातु विमुक्तिदः। प्रभञ्जनपतिर्बाहु करौ कामपितावतु। हस्तौ हंसपतिः पातु पातु सर्वाङ्गुलीर्हरिः। सर्वाङ्गश्चिबुकं पातु पात्वोष्ठौ कालनेमिह। मुखं तु मधुहा पातु दन्तान् दामोदरोऽवतु। नासिकामव्ययः पातु नेत्रे सूर्येन्दुलोचनः। फालं कर्मफलाध्यक्षः पातु कर्णौ महारथः। शेषसायि शिरः पातु केशान् पातु निरामयः। सर्वाङ्गं पातु सर्वेशः सदा पातु सतीश्वरः। इतीदं कवचं पुण्यं वराहस्य महात्मनः। यः पठेत् शृणुयाद्वापि तस्य मृत्युर्विनश्यति। तं नमस्यन्ति भूतानि भीताः साञ्जलिपाणयः। राजदस्युभयं नास्ति राज्यभ्रंशो न जायते। यन्नामस्मरणात् भीताः भूतवेताळराक्षसाः। महारोगाश्च नश्यन्ति सत्यं सत्यं वदाम्यहम्। कण्ठे तु कवचं बुद्ध्वा वन्ध्या पुत्रवती भवेत्। शत्रुसैन्यक्षयप्राप्तिः दुःखप्रशमनं तथा। उत्तातदुर्निमित्तादिसूचितारिष्टनाशनं। ब्रह्मविद्याप्रबोधं च लभते नात्र संशयः। धृत्वेदं कवचं पुण्यं मां धाता परवीरः। जित्वा तु साम्बरीं मायां दैत्येन्द्रानवधिक्षणात्। कवचेनावृतो भूत्वा देवेन्द्रोऽपि सुरारिह। भूम्योपदिष्टकवचधारणान्नरकोऽपि च। सर्वावध्यो जयी भूत्वा महतीं कीर्तिमाप्तवान्। अश्वत्थमूलेर्कवारे नित्यपुष्करणीतटे वराहकवचं जप्त्वा शतवारं पठेद्यति। अपूर्वराज्यसम्प्राप्ति नष्टस्य पुनरागमं। लभते नात्र सन्देहः सत्यमेतन्मयोदितं। जप्त्वा वराहमन्त्रं तु लक्षमेकं निरन्तरं। दशांशं तर्पणं होमं पायसेन घृतेन च। कुर्वन् त्रिकालसन्ध्यासु कवचेनावृतो यदि। भूमण्डलाधिपत्यं च लभते नात्र संशयः। इदमुक्तं मया देवि गोपनीयं दुरात्मनां। वराहकवचं पुण्यं संसारार्णवतारकं। महापातककोटिघ्नं भुक्तिमुक्तिफलप्रदं। वाच्यं पुत्राय शिष्याय सद्वृताय सुधीमते। श्रीसूत उवाच। इति पत्युर्वचः श्रुत्वा देवी सन्तुष्टमानसा विनायकगुहौ पुत्रौ प्रपेदे द्वौ सुराचितौ। कवचस्य प्रभावेन लोकमाता च पार्वती य इदं शृणुयान्नित्यं यो वा पठति नित्यसः समुक्तः सर्वपापेभ्यो विष्णुलोके महीयते। इति श्रीवराहकवचम्। जगज्जालपालं कनकण्ठमालं शरच्चन्द्रफालं महादैत्यकालम्। नभो नीलकायं दुरावारमायं सुपद्मासहायं भजेऽहं भजेऽहम्। सादाम्भोधिवासं गलत्पुष्पहासं जगत्सन्निवासं शतादित्यभासम्। गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसच्चारुवक्त्रं भजेऽहं भजेऽहम्। रमाकण्ठहारं श्रुतिव्रातसारं जलान्तर्विहारं धराभारहारम्। चिदानन्दरूपं मनोज्ञस्वरूपं धृतानेकरूपं भजेऽहं भजेऽहम्। जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनम्। जगज्जन्महेतुं सुरानीककेतुं त्रिलोकैकसेतुं भजेऽहं भजेऽहम्। कृतान्म्रायगानं खगाधीशयानं विमुक्तेर्निधानं हराराधिमानम्। स्वभक्तानुकूलं जगद्वृक्षमूलं निरस्तार्थशूलं भजेऽहं भजेऽहम्। समस्तामरेशं द्विरेफाभक्लेशं जगद्बिम्बलेशं हृदाकाशवेशम्। सदा दिव्यदेहं विमुक्ताखिलेहं सुवैकुण्ठगेयं भजेऽहं भजेऽहम्। बलिष्ठं त्रिलोकी वरिष्ठं गुरूणाङ्गरिष्ठं स्वरूपैकनिष्ठम्। सदा युद्धधीरं महावीरवीरं भवाम्बोधितीरं भजेऽहं भजेऽहम्। रामावामभागं तलानग्ननागं कृताधीनयागं गतारागरागम्। मुनीन्द्रैः सुगीतं सुरैः सम्परीहं गुणौघैरतीतं भजेऽहं भजेऽहम्। इदं यस्तु नित्यं समाधाय चित्तं पठेदस्तकं कष्टहारं मुरारे। स विष्णोर्विशोकं ध्रुवं यतिलोकं जराजन्मशोकं पुनर्विन्दते नो। इति श्री परमहंस स्वामी ब्रह्मानंद विरचितं श्रीहरिस्तोत्रं संपूर्णम्।